ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः अंजनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्रांगाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः
हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते
नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ
हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः हनुमन्ते नमः अञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः
नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय नमः वज्राङ्गाय नमः हनुमन्ते नमः सीतारामप्रियाय नमः ॐ हनुमन्ते नमः आञ्जनीनन्दनाय नमः सीतारामप्रियाय नमः वायुपुत्राय नमः हनुमानाय